प्रकृते प्रकृते क्रिय क्रीय गुण कर्माणि कर्माणि सर्वशः सर्वशः अहंकार अहंकार विमूढ़ विमूढ़ आत्मा आत्मा कर्ता कर्ता अहम् अहम् इति इति मन्यते मन्यते प्रकृते क्रियमाणानि प्रकृते क्रियमाणानि गुणैकर्माणि सर्वशः गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते कर्ताहम् इति मन्यते प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा

ಭೌತಿಕ ಪ್ರಕೃತಿಯ ಮೂರು ಗುಣಗಳಿಂದ ವಾಸ್ತವದಲ್ಲಿ ನಡೆಯುವ ಚಟುವಟಿಕೆಗಳನ್ನು ಸುಳ್ಳು ಅಹಂಕಾರದ ಪ್ರಭಾವದಿಂದ ಮೂಢನಾದ ಮನಸುಳ್ಳವನು ನಾನೇ ಕರ್ತೃ ಎಂದು ಭಾವಿಸುತ್ತಾನೆ

इति मत्वा मत्वा न न सज्जते सज्जते तत्ववित्तु महाबाहो तत्ववित्तु महाबाहो गुणकर्म हो गुणकर्म हो गुणा गुणेशु वर्त गुणा गुणागुणेषु वर्तन्त इति मत्वा न सज्जते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते गुणागुणेषु वर्तन्त इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते ओ मैटि आम्ड् अर्जुन Jnani distinguishes the self as distinct from gunas and karmas. Jnani knows that it is only the gunas in the shape of the senses, mind and others that move among the gunas in the shape of the objects of perception and thus Jnani does not get entangled in them. O Mahabahu Arjunane, Atma Atmavannu. ಗುಣಗಳು ಮತ್ತು ಕರ್ಮಗಳಿಂದ ಭಿನ್ನವಾಗಿ ಗುರುತಿಸುತ್ತಾನೆ ಗುಣಗಳು ಅಂದರೆ ಇಂದ್ರಿಯಗಳು ಮನಸ್ಸು ಮತ್ತು ಇತರರ ರೂಪದಲ್ಲಿ ಮಾತ್ರ ಗುಣಗಳ ನಡುವೆಯೇ ಅಂದರೆ ಗ್ರಹಿಕೆಯ ವಸ್ತುಗಳ ರೂಪದಲ್ಲಿ ಚಲಿಸುತ್ತವೆ ಎಂದು ಜ್ಞಾನಿಗೆ ತಿಳಿದಿದೆ ಆದ್ದರಿಂದ ಜ್ಞಾನಿಯು ಅವುಗಳಲ್ಲಿ ಸಿಕ್ಕಿ ಹಾಕಿಕೊಳ್ಳುವುದಿಲ್ಲ प्रकृते हे प्रकृते हे गुणा गुणा सम्मूढा हा सम्मूढा हा सज्जन्ते सज्जन्ते गुणा गुणा कर्मसु गुने, कर्मसु तान तान अकृत्स्ना अकृत्स्ना विदा हा विदा हा मंदान मंदान कृत्न कृत्स्न वित् नचा विचालयेत, विचालयेत, प्रकृतेर्गुण संमूा सज्जते गुणकर्मसु सज्जते गुणकर्मसु कृत्स्नविदो मन्दान् तान् कृत्स्नविदो मन्दान् कृत्स्न विन्न विचालयेत् कृत्स्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्तेर्गुणकर्मसु प्रकृतेर्गुणसम्मू सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्न विन्न विचालयेत् तान् कृत्स्नविदो मन्दान् कृत्स्न विन्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्न विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् ಕಾರ್ಯಾಚರಣೆಯಿಂದ ಭ್ರಮೆಗೊಂಡವರು ತಮ್ಮ ಕರ್ಮಗಳ ಫಲಿತಾಂಶಗಳಿಗೆ ಆಕರ್ಷಿತರಾಗುತ್ತಾರೆ ಆದರೆ ಈ ಸತ್ಯಗಳನ್ನು ಅರ್ಥ ಮಾಡಿಕೊಳ್ಳುವ ಜ್ಞಾನಿಯು ಅಂತಹ ಅಜ್ಞಾನಿಗಳ ಮನಸ್ಸನ್ನು ಕಳವಳಗೊಳಿಸಬಾರದು